अथैकनवतितमः सर्गः। रुधिरक्लिन्नगात्रस्तु लक्ष्मणः शुभलक्षणः बभूव हृष्टस्तम् हत्वा शत्रुजेतारमाहवे। ततः स जाम्बवन्तम् च हनूमन्तम् च वीर्यवान् सन्निपत्य महातेजास्तांश्च सर्वान्मनौकसः आजगाम ततः शीघ्रम् यत्र सुग्रीवराघवौ विभीषणमवष्टभ्य हनूमन्तम् च लक्ष्मणः। ततो राममभिक्रम्य सौमित्रिरभिवाद्य च तस्थौ भ्रातृसमीपस्थः शक्रस्येन्द्रानुजो यथा निष्टनन्निव चागत्य राघवाय महात्मने आचचक्षे तदा वीरो घोरमिन्द्रजितो वधम् रावणेस्तु शिरश्छिन्नम् लक्ष्मणेन महात्मना न्यवेदयत रामाय तदा हृष्टो विभीषणः श्रुत्वैव तु महावीर्यो लक्ष्मणेनेन्द्रजिद्वधम् प्रहर्षमतुलम् लेभे वाक्यम् चेदमुवाचः साधु लक्ष्मण तुष्टोऽस्मि कर्म चासुकरम् कृतम् रावणेर्हि विनाशेन जितमित्युपधारय सतम् शिरस्युपाघ्राय लक्ष्मणम् कीर्तिवर्धनम् लज्जमानम् बलात् स्नेहादङ्कमारोप्य वीर्यवान् उपवेश्यतमुत्सङ्गे परिष्वज्यावपीडितम् भ्रातरम् लक्ष्मणम् स्निग्धम् पुनः पुनरुदैक्षत शल्यसम्पीडितम् शस्तम् निःश्वसन्तम् तु लक्ष्मणम् रामस्तु दुःखसन्तप्तम् तन्तु निःश्वासपीडितम् मूर्ध्नि चैनमुपाघ्राय भूयः संस्पृश्य चत्वरन् उवाच लक्ष्मणम् वाक्यमाश्वास्य पुरुषर्षभः कृतम् परमकल्याणम् कर्म दुष्करकर्मणा अद्य मन्ये हते पुत्रे रावणम् निहतम् युधि अद्याहम् विजयी शत्रौ हते तस्मिन् दुरात्मनि रावणस्य नृशंसस्य दिष्ट्या वीरत्वया रणे छिन्नो हि दक्षिणो बाहुः सहितस्य व्यपाश्रयः विभीषण हनूमद्भ्याम् कृतम् कर्म महद्रणे अहोरात्रैस्त्रिभिर्वीरः कथञ्चिद्विनिपातितः निरमित्रः कृतोऽस्म्यद्य निर्यास्यति हि रावणः बलव्यूहेन महता निर्यास्यति हि रावणः बलव्यूहेन महता श्रुत्वा पुत्रम् निपातितम् तम् पुत्रवधसन्तप्तम् निर्यान्तम् राक्षसाधिपम् बलेनावृत्य महता निहनिष्यामि दुर्जयम् त्वया लक्ष्मणनाथेन सीता च पृथिवी च मे न दुष्प्रापाहते तस्मिन् छक्रजेतरि चाहवे सतम् भ्रातरमाश्वास्य परिष्वज्य च राघवः रामः सुषेणम् मुदितः समाभाष्येदमब्रवीत् विशल्योऽयम् महाप्राज्ञ सौमित्रिर्मित्रवत्सलः यथा भवति सुस्वस्थस्तथा त्वम् समुपाचर विशल्यः क्रियताम् क्षिप्रम् सौमित्रिः स विभीषणः रक्षवाणरसैन्यानाम् शूराणाम् द्रुमयोधिनाम् ये चाप्यन्येऽत्र युध्यन्ति सशल्याव्रणिनस्तथा तेऽपि सर्वे प्रयत्नेन क्रियन्ते सुखिनस्त्वया एवमुक्तः स रामेण महात्मा हरियूथपः लक्ष्मणाय ददौ नस्तः सुषेणः परमौषधम् स तस्य गन्धमाघ्राय विशल्यः समपद्यत तदा निर्वेदनश्चैव सम्रूढव्रण एव च विभीषणमुखानाम् च सुहृदाम् राघवाज्ञया सर्ववानरमुख्यानाम् चिकित्सामकरोत्तदा ततः प्रकृतिमापन्नो हृतशल्यो गतक्लमः सौमित्रिर्मुमुदे तत्र क्षणेन विगतज्वरः तदैव रामः प्रवगाधिपस्तथा विभीषणश्चर्क्षपतिश्च वीर्यवान् अवेक्ष्य सौमित्रिमरोगमुत्थितम् मुदा ससैन्याः सुचिरम् जहर्षिरे अपूजयत्कर्म स लक्ष्मणस्य सुदुष्करम् दाशरथिर्महात्मा बभूव हृष्टो युधि वानरेन्द्रो निशम्यतम् शक्रजितम् निपातितम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 91तमः सर्गः।